जनस्य योजयते विघ्नं विनिघ्नं स्मृतस्तं वृन्दारकवृन्दवन्दितपदं नत्वा मतङ्गाननं पाटिं सद्गणितस्य वच्मि चतुरप्रीतिप्रदां प्रस्फुटां संक्षिप्ताक्षरकोमलामल्पदैर्लालित्यलीलावतीं। जय श्रीराम। सर्वे अंत्यवासिनः पश्येयुः। लीलावती नाम्नः एकः ग्रन्थः वर्तते। तस्मिन् कृतिकरणस्य चतुर्धा प्रक्रियाः वर्णिताः। तन्मध्ये या चतुर्था प्रक्रिया वर्तते सा वर्तते इष्टोनयुगराशिवधकृतिस्य दिष्टस्य वर्गेन समन्वितो वा इति इयं प्रक्रिया वर्तते। एतद् श्लोकः मया पठितः। तस्मिन् कृतिकरणस्य चतुर्था प्रक्रिया वर्णिता। एतस्य पदच्छेदः इत्थं भवति: इष्टोनयुक् राशिवधः कृतिः स्यात् इष्टस्य वर्गेन समन्वितः वा। एतस्य अन्वयः इत्थं भवति: इष्टोनयुगराशिवधः इष्टस्य वर्गेन समन्वितः कृतिः स्यात् इत्यत्र यद् वा यद्दृश्यते सर्वैः स विकल्पार्थकः वर्तते। इत्युक्ते इयं या प्रक्रिया वर्तते सा चतुर्था अस्ति। अतः प्रथमा द्वितीया जाता तृतीया अपि जाता। भवन्तः यदि अनया प्रक्रिया यदि कृतिः कर्तुं शक्नोति चेत् अनया करोतु। अतः इत्यस्य कृते विकल्पाय विकल्पप्रदर्शनाय वा इति दृष्टं। पश्यतु, अनेन सूत्रेण इदानीम् एका उदाहरणं करणीयं वर्तते। 25 इति इयं या संख्या वर्तते, एतस्याः संख्यायाः अत्र कृति अपेक्षिता। तस्य कृते अहम् अत्र प्रश्नार्थकचिह्नं दत्तवान्। अतः एतस्य भावः भवति 25 इति या संख्या वर्तते तस्य कृति का। तर्हि एतत् सूत्रं वदति: पश्येयुः इष्टोणयुक् इष्टयुक् च राशिः तयोः राश्योः वधः करणीयः। तर्हि अत्र इष्टराशि का, या गणितकरणाय सरला भवेत् सा इष्टराशि अत्र ग्रहणीया। अतः मया 5 इति संख्या धारिता इष्टरूपेण। अतः 5 अत्र इष्टराशेः किं करणीयं चेत् लीलावतीकाराः वदन्ति इष्टोण या इष्टसंख्या वर्तते सा उनकरणीया। कस्याः संख्यायाः उनकरणीयं? तर्हि या वर्गसंख्या या कृतिसंख्या वर्तते ततः उनकरणीया। अतः अत्र वर्गसंख्या वर्तते 25, ततः इष्टसंख्या उणे कृते सति 20 आगमिष्यति च। अग्रे सूत्र वदति इष्टोण कृते सति इष्टयुक् अपि करणीयम्। अतः इष्टा संख्या वर्तते 5, वर्गसंख्या वर्तते 25, सा 25 संख्या 5 इति अनेन युक् इत्युक्ते युक् कृता कृते सति च 25 धन 5 इज इक्वल टू भवति 30 इत्युक्ते 30 संख्या भवति। तर्हि इष्टोण राशि जाता 20, इष्टयुग् राशि च जाता 30। इष्टोणयुग् राशि इदानीं ज्ञातं, सर्वैः ज्ञातम्। अग्रे किं करणीयं चेत् लीलावतीकाराः वदन्ति वधः करणीयः। कस्य वधः करणीयः? तर्हि ये राशि इष्टोण एका राशि द्वितीया राशि च इष्टयुग् राशि ये प्राप्ते राशि तयोः वधः करणीयः। वधः इत्युक्ते किम्? अहम् आदौ एव लिखितवान् गुणाकारः। मराठ्यां गुणाकारः वदति। संस्कृते तस्य कृते बहवः शब्दाः वर्तन्ते, तन्मध्ये एकः वर्तते वधः इति। अतः वधः कृते 30 एतेन सह 20 एतस्य वधः कृते सति
षड्शतम आयाति। तर इयं का राशि वर्तते? इष्टोन युगराश्याः वधः कृते सति एतद् उत्तरम् आगतम्। अतः षड्शतमिति इष्टोन युगराशि वधः अस्ति। अतः एतत् किं वर्तते? हा, इतः अग्रे एतत् नास्ति नो? एतत् तु अहम् उदाहरणरूपेण सर्वेषां कृते दत्तवान् नो? एतस्य प्रयोजनमेव न वर्तते अत्र। सर्वेषां कृते उदाहरणरूपेण अहं यद् दत्तवान् सद् 37 इति या संख्या आसीत् सा। हा, तर्हि अग्रे अन्वयरूपेण एतस्य श्लोकस्य अर्थः करणीयः। इष्टोन युगराशि वधः, अत्र यावत्पर्यन्तं प्रवासः जातः, यात्रा जाता यावत्पर्यन्तम्। अग्रे वदति इष्टस्य वर्गेन, इष्टस्य वर्गेन इत्यत्र अपि वर्गेन इत्यत्र या तृतीया दृश्यते तमपि इदानीन्तनं ध्याने न स्थापयतु, केवलम् इष्टस्य वर्ग इति यावदेव ध्याने स्थापयतु। अतः इष्टा संख्या का वर्तते? 5। अतः 5 इत्यस्य कृति का भविष्यति? 5 एतस्य वर्गः क भवति? 25 इति भवति। इत्युक्ते 5 पंचवारम् इत्युक्ते 5 इत्यस्य 25 इति कृतिः भवति। अतः एतत् जातम् इष्टस्य वर्गः। तृतीय इदानीम् अहं न उक्तवान्। इष्टस्य वर्गः, इष्टस्य वर्गः निष्कासितं चेत् इष्टोन युगराशि वधः षड्शतं वर्तते, इष्टस्य वर्गः 25 वर्तते। अतः अग्रे किं करणीयं? वर्गेन समन्वितः यद् इष्टराशेः वर्गः कृतिः कृता तेन समन्वितं करणीयं वर्तते। तस्य समन्वयः केन सह करणीयं? तर्हि इष्टोन युगराशि वधः यद् आगतं तेन सह इष्टस्य वर्गस्य समन्वयः करणीयः। अतः षड्शतम् इष्टोन युगराशि वधः, अत्र तद् वधः वर्तते। इष्टोन युगराशि वधः। पुनः इष्टस्य वर्गः, इष्टस्य वर्गः किं वर्तते? 25। अतः तस्य समन्वयः इत्युक्ते किं? मराठ्यां बेरीज वदति, संस्कृते तस्य कृते समन्वयः। हा, बेरीज इत्यस्य कृते अपि संस्कृते बहूनि शब्दानि प्रयुज्यन्ते। तर्हि अत्र समन्वयः इति श्लोकपूरणार्थं मन्यतां किञ्चिदपि करणीयं वर्तते तेषां मनसि, तस्य कृते तेन समन्वितः अत्र शब्दः प्रयुक्तः। अतः समन्वयः कृते सति किम् आगतं? 25+600 आगतं। संख्यानां वामतो गतिः 25 एतस्य पठनम् आदौ पुनश्च 600 एतस्य पठनं भवेत्। 625 इति यद् मराठ्यां वदति, संस्कृते तथा नास्ति। कापि संख्या वर्तते तस्य वाचनं यदा यदा भवति सद् वामतो गतिः। 25+600, 25+600, 25 आहेत शिल्लक असे 600, म्हणजे 625, 25+600 आगतम्। एतत् किं वर्तते? अत्र मया लिखितं कृतिः इति। कृतिः स्यात्, अत्र क्रियापदः वर्तते स्यात्, अतः कृतिः स्यात्। एतद् एव मुख्य उत्तरं वर्तते। यद् आदौ लिखितम् अस्ति 25 या संख्या वर्तते तस्याः संख्यायाः कृति का, तर्हि तस्य उत्तरम् आगतं 25 या संख्या वर्तते तस्याः संख्याः कृति वर्तते 25+600। अतः उत्तरम् आगतम् इष्टोन युगराशि वधः कृतिस्या दिष्टस्य वर्गेन समन्वितो वा। एतस्य अग्रे इदानीन्तनं वर्ग कृतिकरणस्य या प्रक्रिया ये प्रक्रिये सन्ति सर्वाः जाताः। इतः अग्रे घनकरणस्य प्रक्रिया वर्तन्ते वा वर्गमूलस्य कृतिमूलस्य प्रक्रिया वर्तते, सः श्वाप्रभृतिः पठेत्। इदानीन्तनम् अस्तु। जय श्रीराम। ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते
पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते. पुंडलीकवरदा हरिविठ्ठल श्री ज्ञानदेव तुकाराम आदि शक्तिमुक्ताबाई श्री गुरु वक्ते महाराज की जय. सद्गुरु जोग महाराज की जय.